గోవింద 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 गणपतिगं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामभित्र्यवतु। श्रीमहागणाधिपतये नमः। श्रीमहासरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। अस्या अमृतम् यद्वीर्यम् वीर्यम् तद्दर्भाः दर्भास्तस्मिन् जुहोति प्रैव एव जायते नादः अन्नादो भवति अन्नाद इत्यन्नादः भवति यस्यैव एवं जुह्वत्येताः एता वै देवताः अग्नेः पुरस्ताद्भागास्ताः पुरस्ताद्भागा इति पुरस्ताद् भागाः ता एव प्रीणात्यथो चक्षुः अथो इत्यथो चक्षुरेव अग्नेः पुरस्तादु दधात्यनन्धः आनन्दो भवति यः य एवं वेदावः आपो वै वा इदमग्रे सलिलमासीत् स प्रजापतिः पुष्करपर्णे प्रजापतिरिति प्रजापतिः पुष्करपर्णे वादः पुष्करपर्ण इति पुष्करपर्णे वातो भूतो लेलायत् स प्रतिष्ठामिति प्रतिष्ठां नाविन्दत अविन्दत सः स तस्मिन् अग्निमचिनुत तदियमभवत् ततो वै सः स प्रत्यतिष्ठद्यां उपादधादित्युपादधात् तच्छिरः अभवत् सा प्राचीदिग् दिग्यां यां दक्षिणतः
दक्षिणत उपादधात् उपादधात् सः उपादधादित्युपा अदधात् स दक्षिणः दक्षिणः पक्षः पक्षोऽभवत् अभवत् सा दक्षिणा दक्षिणादिक् दिग्याम् याम् पश्चात् पश्चादुपादधात् उपादधात् तत् उपादधादित्युपा अदधात् तत्पुच्छम् पुच्छमभवत् अभवत् सा प्रतीची प्रतीचीदिक् दिग्याम् यामुत्तरतः उत्तरत उपादधात् उत्तरत इत्युत्तरतः उपादधात् सः उपादधादित्युपा अदधात् स उत्तरः उत्तरः पक्षः उत्तर इत्युत्तरः पक्षोऽभवत् अभवत् सा सोदीची उदीचीदिक् दिग्याम् यामुपरिष्टात् उपरिष्टादुपादधात् उपादधात् तत् उपादधादित्युपा अदधात् तत्पृष्ठम् पृष्ठमभवत् अभवत् सा सोर्ध्वा ऊर्ध्वादिक् दिगियम् इयम् वै वा अग्निः अग्निः पञ्चेष्टकः पञ्चेष्टकस्तस्मात् पञ्चेष्टक इति पञ्च इष्टकः तस्माद्यद् यदस्याम् अस्याम् अभीष्टकान् इष्टकान् कृन्दन्त्यभि अभिशर्करान् शर्करादो सर्वा वै वा इयम् वयोभ्यो नक्तम् वयोभ्य इति वयःभ्यः नक्तम् दृशे दीप्यते तस्मादिमाम् वयागुंसि नक्तम् नाधि अध्यासते आसते यः य एवम् विद्वानग्निम् चिनुते प्रत्येव एव तिष्ठत्यभिदिशः दिशो जयति आग्नेयः आग्नेयो वै ब्राह्मणस्तस्मात् ब्राह्मणाय सर्वासु दिक्ष्वर्धुकम् अर्धुकग्रस्वामेव दिशमनु अन्वेति अपां वै वा अग्निः कुलायम् तस्मादापः आपोऽग्निम् अग्निगुंहारुकाः स्वामेव तद्योनिम् प्रविशन्ति विशन्ति संवत्सरमिति संवत्सरम् मुख्यम् भृत्वा द्वितीये संवत्सरे संवत्सर आग्नेयम् संवत्सर इति संवत्सरे अष्टाकपालन्निः अष्टाकपालमित्यष्टाकपालम् ववेदैन्द्रम् ऐन्द्रमेकादशकपालम्
एकादशकपालम् वैश्वदेवम् एकादशकपालमित्येकादशकपालम् वैश्वदेवम् द्वादशकपालम् वैश्वदेवमिति वैश्वदेवम् द्वादशकपालम् बारहस्पत्यम् द्वादशकपालमिति द्वादशकपालम् बारहस्पत्यम् चरुम् वैष्णवम् वैष्णवम् त्रिकपालम् त्रिकपालम् तृतीये त्रिकपालमिति त्रिकपालम् तृतीये संवत्सरेऽभिजिता संवत्सर इति संवत्सरे अभिजिता यजेत अभिजितेत्यभिजिता यजेत यदष्टाकपालः अष्टाकपालो भवति अष्टाकपाल इत्यष्टाकपालः भवत्यष्टाक्षरा अष्टाक्षरा गायत्री अष्टाक्षरेत्यष्टाक्षरा गायत्र्याग्नेयम् आग्नेयम् गायत्रम् गायत्रम् प्रातः सवनम् प्रातः सवनम् प्रातः सवनम् प्रातः सवनमिति प्रातः सवनम् प्रातः सवनमेव प्रातः सवनमिति प्रातः सवनम् एव तेन दाधार गायत्री गायत्री छन्दः छन्दो यदेकादशकपालः एकादशकपालो भवति एकादशकपाल इत्येकादशकपालः भवत्येकादशाक्षरा एकादशाक्षरा त्रिष्टुक् एकादशाक्षरेत्येकादश अक्षरा त्रिष्टुभैन्द्रम् ऐन्द्रम् त्रैष्टुभम् त्रैष्टुभम् माध्यन्दिनम् माध्यन्दिनगो सवनम् सवनम् माध्यन्दिनम् माध्यन्दिनमेव एव सवनम् सवनम् तेन दाधार त्रिष्टुभम् त्रिष्टुभम् छन्दः छन्दो यद्वादशकपालः द्वादशकपालो भवति द्वादशकपाल इति द्वादशकपालः भवति द्वादशाक्षरा द्वादशाक्षरा जगति द्वादशाक्षरेऽधि द्वादश अक्षरा जगति वैश्वदेवम् जागतम् वैश्वदेवमिति वैश्वदेवम् जागतम् तृतीयसवनम् तृतीयसवनमिति तृतीयसवनम् तृतीयसवनमेव तृतीयसवनमिति तृतीयसवनम् एव तेन दाधार जगति छन्दः छन्दो यद्बारहस्पत्यः बारहस्पत्यश्चरुः चरुर्भवति भवति ब्रह्म वै देवानाम् बृहस्पतिर्ब्रह्म ब्रह्मैव एव तेन दाधार यद्वैष्णवः वैष्णवस्त्रिकपालः त्रिकपालो भवति त्रिकपाल इति त्रिकपालः भवति यज्ञः यज्ञो वै विष्णुः विष्णुर्यज्ञम् यज्ञमेव एव तेन दाधार तृतीये संवत्सरेऽभिजिता संवत्सर इति संवत्सरे अभिजिता यजते अभिजितेत्यभिजिता यजतेऽभिजित्यै
अभिजित्यै यत् अभिजित्या इत्यभिजित्यै यत्संवत्सरम् संवत्सरमुख्यम् संवत्सरमिति संवत्सरम् मुख्यम् बिभर्ति बिभर्तीवम् इममेव एव तेन तेन लोकम् लोकज्ञः स्पृणोति स्पृणोति यद् यद्विलीये विलीये संवत्सरे संवत्सरे अग्निम् संवत्सर इति संवत्सरे अग्निम् चिनुते चिनुतेऽन्तरिक्षम् अन्तरिक्षमेव एव तेन तेन स्पृणोति स्पृणोति यत् यत्तृतीये तृतीये संवत्सरे संवत्सरे यजते संवत्सर इति संवत्सरे यजते अमुमेव एव तेन तेन लोकम् लोकज्ञः स्पृणोति स्पृणोत्येतम् एतम् वै परः पर आत्नारः आत्नारः कक्षीवान् कक्षीवागो औषिजः कक्षीवानिति कक्षीवान् औषिजो वीतहव्यः वीतहव्यः श्रायसः वीतहव्य इति वीताहव्यः श्रायसस्त्रसदस्युः त्रसदस्युः पौरुगुत्स्यः पौरुगुत्स्यः प्रजाकामाः पौरुगुत्स्य इति पौरुगुत्स्यः प्रजाकामा अचिन्वता प्रजाकामा इति प्रजाकामाः अचिन्वत ततः ततो वै ते सहस्रगो सहस्रम् पुत्रान् सहस्रगो सहस्रमिति सहस्रम् पुत्रानविन्दन्त अविन्दन्त प्रथते प्रजया पशुभिः प्रजयेति प्रजया पशुभिस्ताम् पशुभिरिति पशुभिः मात्रामाप्नोति आप्नोति यान्ते ते गच्छन् अगच्छन् यः य एवम् विद्वानेतम् अग्निम् चिनुत इति चिनुते प्रजापतिरग्निम् प्रजापतिरिति प्रजापतिः अग्निमचिनुत अचिनुत सः स क्षुरपविः क्षुरपविर्भूत्वा क्षुरपविरिति क्षुरपविः भूत्वा तिष्ठत् अधिष्ठत्तम् तम् देवा बिभ्यतः बिभ्यतो उपायन् आयन्ते ते छन्दोभिरात्मानम् छन्दोभिरिति छन्दःभिः आत्मानम् उपायन् आयन्तत् तच्छन्दसाम् छन्दस्त्वम् ब्रह्मा छन्दस्त्वमिति छन्दः त्वम् ब्रह्म वै छन्दागुंसि ब्रह्मणः ब्रह्मण एतद्रूपम् यत्कृष्णाजिनम् कृष्णाजिनमिति कृष्णा अजिनम् कार्ष्णी उपानहौ कार्ष्णी इति कार्ष्णी उपानः मुञ्चते छन्दोभिरेव छन्दोभिरिति छन्दःभिः एवात्मानम्
छादयित्वा छादयित्वाग्निम् उपचरति चरत्यात्मनः आत्मनो हिगुंसायै अहिगुंसायै देवनिधिः देवनिधिर्वै देवनिधिरिति देवानिधिः वा एषः एष निधीयते धीयते यद् यदग्निः अग्निरन्ये अन्ये वा वै निधिमगुप्तम् निधिमिधिम् अगुप्तम् विन्दन्ति न वा प्रजानाति उहामा आक्रामति क्रामत्यात्मानम् आत्मानमेव अधिपाम् कुरुते अधिपामित्यधिपाम् कुरुते गुप्त्या अथो खलु अथो इत्यथो खल्वाहुः आक्रम्येति आक्रम्येत्याक्रम्य इति नैरहृत्युखा नैरहृतीति नैरहृति उखायद् यदाक्रामेत् आक्रामेन्निरहृत्यै आक्रामेदित्याक्रामेत् निरहृत्या आत्मानम् निरहृत्या इति निहृत्यै आत्मानमपि दध्यात् तस्मान्नाक्रम्य आक्रम्य पुरुषशीर्षम् आक्रम्येत्याक्रम्य पुरुषशीर्षमिति पुरुषशीर्षम् उपदधाति दधाति गुप्त्या अथो यथा अथो इत्यथो यथा ब्रूयादेतत् एतन्मे गोपायेति इति तादृगेव तत्प्रजापतिः प्रजापतिर्वै प्रजापतिरिति प्रजापतिः वा अथर्वाग्निः अग्निरेव दध्यङ्गाथर्वणः तस्येष्टकाः इष्टका अस्थान्येतम् एतगुंहा ऋषिरभ्यनुवाच अभ्यनुवाचेन्द्रः अनुवाच इन्द्रो दधीचः दधीचो अस्थभिरित्यस्थाभिः इति यदिष्टकाभिरग्निम् चिनोति सात्मानमिति सा आत्मानम् अग्निम् चिनुते सात्मामुष्मिन् सात्मेति सा आत्मा अमुष्मिल्लोके भवति यः य एवम् वेद शरीरम् वै वा एतदग्नेर्यत् यच्चित्यः चित्य आत्मा वैश्वानरो
यच्चिदे चिदे वैश्वानरम् वैश्वानरम् जुहोति जुहोति शरीरम् शरीरमेव एव सर्गस्कृत्याभ्यारोहति अभ्यारोहति शरीरम् अभ्यारोहतीत्यभि आरोहति शरीरम् वै वा एतद् यजमानः यजमानः सर्गस्कुरुते कुरुते यदग्निम् चिनुदे चिनुदे यच्चिदे चिदे वैश्वानरम् जुहोति जुहोति शरीरम् शरीरमेव एव सर्गस्कृत्यात्मनाभ्यारोहति अभ्यारोहति तस्मात् अभ्यारोहतीत्यभि आरोहति तस्मात् तस्य नावा अवद्यन्ति द्यन्ति जीवन्नेव एव देवानपि अप्येति एति वैश्वानर्यच्च ऋचा पुरीशमुपदधाति इयं वै वा अग्निर्वैश्वानरः तस्यैषा एषा यत्पुरीशमग्निमेव एव वैश्वानरम् चिनुत एषा वै वा अग्नेः प्रिया तनोर्यद्वैश्वानरः प्रियामेव अस्य अवरुन्धे रुन्ध इति रुन्धे अग्नेर्वै दीक्षया देवा विराजमाप्नुवन् विराजमिति विराजम् आप्नुवन्ति तिस्रो रात्रिर्दीक्षितः दीक्षितः स्यात् त्रिपदा विराट् त्रिपदेति त्रिपदा विराजम् विराडिति विराट् विराजमाप्नोति विराजमिति विराजम् आप्नोति रात्रिर्दीक्षितः स्यात् षड्वै वा ऋतवः संवत्सर इति संवत्सरो विराट् संवत्सर इति संवत्सरः विराजम् विराडिति विराट् विराजमाप्नोति विराजमिति विराजम् आप्नोति दश रात्रिर्दीक्षितः दशाक्षरा विराट् दशाक्षरेति दश अक्षरा विराजम् विराडिति विराट् विराजमाप्नोति विराजमिति विराजम् आप्नोति द्वादश रात्रिर्दीक्षितः स्याद्वादश मासाः संवत्सरः
संवत्सरः संवत्सरः संवत्सर इति संवत्सरः संवत्सरो विराट् संवत्सर इति संवत्सरः विराट् विराजम् विराडिति विराट् विराजमाप्नोति विराजमिति विराजम् आप्नोति त्रयोदश त्रयोदश रात्रिः त्रयोदशेति त्रयः दश रात्रिर्दीक्षितः दीक्षितः स्यात् त्रयोदश त्रयोदश मासाः त्रयोदशेति त्रयः दश मासाः संवत्सरः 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 संवत्सर इति संवत्सरः संवत्सरो विराट् संवत्सर इति संवत्सरः विराट् विराजम् विराडिति विराट् विराजमाप्नोति विराजमिति विराजम् आप्नोति पञ्चदश पञ्चदश रात्रिः पञ्चदशेति पञ्चदश रात्रिर्दीक्षितः दीक्षितः स्यात् पञ्चदश पञ्चदश वै पञ्चदशेति पञ्चदश वा अर्धमासस्य अर्धमासस्य रात्रयः अर्धमासस्येत्यर्धमासस्य रात्रयोर्धमासशः अर्धमासशः संवत्सरः अर्धमासश इत्यर्धमासशः संवत्सर आप्यते संवत्सर इति संवत्सरः आप्यते संवत्सरः संवत्सरो विराट् संवत्सर इति संवत्सरः विराट् विराजम् विराडिति विराट् विराजमाप्नोति विराजमिति विराजम् आप्नोति सप्तदश सप्तदश रात्रिः सप्तदशेति सप्तदश रात्रिर्दीक्षितः दीक्षितः स्यात् द्वादश द्वादश मासाः मासाः पञ्च पञ्चर्तवः ऋतवः सः स संवत्सरः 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 संवत्सर इति संवत्सरः संवत्सरो विराट् संवत्सर इति संवत्सरः विराट् विराजम् विराडिति विराट् विराजमाप्नोति विराजमिति विराजम् आप्नोति चतुर्विंशतिम् चतुर्विंशतिगो रात्रिः चतुर्विंशतिमिति चतुर्विंशतिम् रात्रिर्दीक्षितः दीक्षितः स्यात् चतुर्विंशतिः चतुर्विंशतिरर्धमासाः चतुर्विंशतिरिति चतुर्विंशतिः अर्धमासाः संवत्सरः अर्धमासा इत्यर्धमासाः संवत्सरः संवत्सरः संवत्सर इति संवत्सरः संवत्सरो विराट् संवत्सर इति संवत्सरः विराट् विराजम् विराडिति विराट् विराजमाप्नोति विराजमिति विराजम् आप्नोति त्रिगुंशतम् त्रिगुंशतगो रात्रिः रात्रिर्दीक्षितः दीक्षितः स्यात् त्रिगुंशदक्षरा त्रिगुंशदक्षरा विराट् त्रिगुंशदक्षरेति त्रिगुंशत अक्षरा विराट् विराजम् विराडिति विराट् विराजमाप्नोति विराजमिति विराजम् आप्नोति मासम् मासम् दीक्षितः
दीक्षितः स्यात् स्याद्यः यो मासः मासः सः स संवत्सरः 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 संवत्सर इति संवत्सरः संवत्सरो विराट् संवत्सर इति संवत्सरः विराट् विराजम् विराडिति विराट् विराजमाप्नोति विराजमिति विराजम् आप्नोति चतुरः चतुरो मासः मासो दीक्षितः दीक्षितः स्यात् स्याच्चतुरः चतुरो वै वा एतम् मासः मासो वसवः वसवो बिभरुः अबिभरुस्ते ते पृथिवीमा आजयन् अजयन् गायत्रीं छन्दः छन्दोष्टौ अष्टौ रुद्राः रुद्रास्ते तेऽन्तरिक्षम् अन्तरिक्षमा आजयन् अजयन् त्रिष्टुभम् छन्दः छन्दो द्वादशादित्याः आदित्यास्ते ते दिवमा आजयन् अजयन् जगतीं छन्दः छन्दो ततो वै ते व्यावृतमगच्छन् व्यावृतमिति आवृतम् अगच्छन् श्रेष्ठ्यम् देवानां तस्माद् द्वादश मासः मासो भृत्वा अग्निम् चिन्वीत द्वादश मासाः संवत्सरः संवत्सर इति संवत्सरः संवत्सरोऽग्नि संवत्सर इति संवत्सरः अग्निश्चित्यः तस्याहोरात्राणि अहोरात्राणीष्टगाः अहोरात्राणीत्यः रात्राणि इष्टगा आप्तेष्टकमेनम् आप्तेष्टकमित्याप्ता इष्टकम् एनम् चिनुतेऽथो अथो व्यावृतम् अथो इत्यथो व्यावृतमेव व्यावृतमिति आवृतम् एव गच्छति श्रेष्ठ्यम् समानानामिति समानानाम् सुवर्गाय वै सुवर्गायेति सुवः गाय वा एष लोकाय चीयते यदग्निः अग्निस्तम् यत् अन्वारोहेत् सुवर्गात् अन्वारोहेदित्यनु आरोहेत् सुवर्गाल्लोकात् सुवर्गादिति सुवहात् लोकाद्यजमानः यजमानो हीयेत पृथिवीमा आक्रमिषम् प्राणः प्राणो प्राण इति प्राणः हासीदन्तरिक्षमा आक्रमिषम् प्रजामा प्रजेति प्राजा हासीद्दिवम् दिभमा
अक्रमिषगो सुवः सुवरगन्मा अगन्मेति इत्याह आहैषः एष वै वा अग्नेः अग्नेरन्वारोहः अन्वारोहस्तेन अन्वारोह इत्यनो आरोहः ते वैव एवैनम् एनमन्वारोहति अन्वारोहति सुवर्गस्य अन्वारोहतीत्यनो आरोहति सुवर्गस्य लोकस्य सुवर्गस्येति सुवर्गस्य लोकस्य समष्ट्यै समष्ट्यै यद् समष्ट्या इति समष्ट्यै यत्पक्षसंहिता पक्षसंहितां विनुयात् पक्षसंहितामिति पक्षा संहिताम् विनुयात् कनीयागुंसम् कनीयागुंसं यज्ञक्रतुम् यज्ञक्रतुमुपा यज्ञक्रतुमिति यज्ञक्रतुम् उभेयात् यात् पापीयसी पापीयस्यस्य अस्यात्मनः आत्मनः प्रजा प्रजा स्यात् प्रजेति प्राजा स्याद्वेदि संहिताम् वेदि संहिताम् विनोति वेदि संहितामिति वेदि संहिताम् विनोति ज्यायागुंसम् ज्यायागुंसमेव एव यज्ञक्रतुम् यज्ञक्रतुमुपा यज्ञक्रतुमिति यज्ञक्रतुम् उपैति एति नास्य अस्यात्मनः आत्मनः पापीयसी पापीयसी प्रजा प्रजा भवति प्रजेति प्राजा भवति सहस्रम् सहस्रम् चिन्वीता चिन्वीत प्रथमम् प्रथमम् चिन्वानः चिन्वानः सहस्रसंहितः सहस्रसंहितो वै सहस्रसंहित इति सहस्रसंहितः वा अयम् अयम् लोकः लोक इमम् इममेव एव लोकम् लोकमभिजयति जयति द्विसहस्रम् द्विसहस्रम् चिन्वीता द्विसहस्रमिति द्विसहस्रम् चिन्वीत द्वितीयम् द्वितीयम् चिन्वानः चिन्वानो द्विसहस्रम् द्विसहस्रम् वै द्विसहस्रमिति द्विसहस्रम् वा अन्तरिक्षम् अन्तरिक्षमन्तरिक्षम् अन्तरिक्षमेव अभिजयति जयति त्रिसहस्रम् त्रिसहस्रम् चिन्वीता त्रिसहस्रमिति त्रिसहस्रम् चिन्वीत तृतीयम् तृतीयम् चिन्वानः चिन्वानस्त्रिसहस्रः त्रिसहस्रो वै त्रिसहस्र इति त्रिसहस्रः वा असौ असौ लोकः लोकोमुम् अमुमेव एव लोकम् लोकमभिजयति जयति जानुदघ्नम् जानुदघ्नम् चिन्वीता जानुदघ्नमिति जानुदघ्नम् चिन्वीत प्रथमम् प्रथमम् चिन्वानः चिन्वानो गायत्र्या गायत्र्यैव एवमेवम् इमम् लोकम् लोकमभ्यारोहति अभ्यारोहति नाभिदघ्नम् अभ्यारोहतीत्यभि आरोहति नाभिदघ्नम् चिन्वीता नाभिदघ्नमिति नाभिदघ्नम् चिन्वीत द्वितीयम् द्वितीयम् चिन्वानः चिन्वानस्त्रिष्टुभा त्रिष्टुभैव एवान्तरिक्षम् अन्तरिक्षमभ्यारोहति अभ्यारोहति ग्रीवदघ्नम्
अभ्यारोहतीत्यभि आरोहति ग्रीवदघ्नम् चिन्वीत ग्रीवदघ्नमिति ग्रीवदघ्नम् चिन्वीत तृतीयम् तृतीयम् चिन्वानः चिन्वानो जगत्या जगत्यैव एवामुम् अमुम् लोकम् लोकमभ्यारोहति अभ्यारोहति न अभ्यारोहतीत्यभि आरोहति नाग्निम् अग्निम् चित्वा चित्वा रामामुपा उपेयात् यादयोनौ अयोनौ रेतः रेतो धास्यामि धास्यामीति इति न द्वितीयम् द्वितीयम् चित्वा चित्वान्यस्य अन्यस्य स्त्रियम् स्त्रियमुपा उभेयात् यान्न न तृतीयम् तृतीयम् चित्वा चित्वा काञ्चन चनोपा उभेयात् याद्रेतः रेतो वै वा एतद् एतन्नि निधत्ते धत्ते यद् यदग्निम् अग्निम् चिनुते चिनुते यद् यदुपेयात् उपेयाद्रेतसा उपेयादित्युपायात् रेतसा वियुध्येत वृध्येताथो अथो खलु अथो इत्यथो खल्वाहुः आहुरप्रजस्यम् अप्रजस्यम् तत् अप्रजस्यमित्यप्रजस्यम् तद्यद् यन्न नोपेयाद् उपेयादिति उपेयादित्युपायाद् इति यद् यद्रेतस्य चौ रेतस्य चावुपदधाति रेतस्य चाविति रेतः सिचौ उपदधाति ते उपदधातीत्युपदधाति ते एव इति ते एव यजमानस्य रेतः रेतो विभृतः विभृतस्तस्मात् तस्मादुप उपेयात् याद्रेतसः रेतसा स्कन्दाय अस्कन्दाय त्रीणि वावरेतागुंसि रेतागुंसि पिता पिता पुत्रः पुत्रः पौत्रः पौत्रो यद् श्रियकान्ताय कल्याणनिधये विधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् हरिः ओम्। Om Namo